पुष्कराद्यानि तीर्थानि गंगाद्याः सरितस्तथा आगच्छन्तु पवित्राणि स्नानकाले सदा मम गंगे च यमुने चैव गोदावरी सरस्वती नर्मदे सिंधु कावेरी जलेऽस्मिन् सन्निधिं कुरु चंद्रभागे महाभागे शरणागत वत्सले गंडकी सरयूयुक्ता समासाद्य पुनीहमां सर्वाणि यानि तीर्थानि पापमोचन हेतवः आयान्तु स्नानकालेऽस्मिन् क्षणं कुर्वन्तु सन्निभम् कुरुक्षेत्र गया गंगा प्रभास पुष्कराणि च एतानि पुण्यतीर्थानि स्नानकाले भवन्त्विह त्वं राजा सर्वतीर्थानां त्वमेव जगतः पिता याचितं देहि मे तीर्थं तीर्थराज नमोस्तुते तीर्थराज नमोस्तुते।